नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः तिङन्तप्रकरणे भ्वादिपाठे भवतां समेषां श्रोतॄणां स्वागतं वर्तते। 80 पाठाः सम्पन्नाः। अद्य 81तमः पाठः प्रारभ्यते। विगते पाठे कर्ज व्यथने खर्ज पूजने च इति धातुपर्यन्तं धातूनां रूपाणि निगदितानि। ततः अग्रे अद्य अजगतिक्षेपणयोः अस्य धातोः प्रयोगान् वक्तुं प्रक्रम्यते। अज धातुः वर्तते गतौ अर्थे क्षेपणे च अर्थे। क्षिप प्रेरणे क्षेपणं प्रेरणं। भल्लं क्षिपन्ति क्रीडकाः भल्लक्षेपण क्रीडायां भल्लास्त्रं क्षिपन्ति। लटि तु कश्चन विशेषो नास्ति। धातोः लटि तिपि शपि सम्मेलने रूपं सिद्धम्। एवमेव अन्येषु अपि प्रत्ययेषु लटि तु रूपाणि सिद्धप्रायाणि सन्ति। अजति अजतः अजन्ति अजसि अजथः अजथा अजामि अजावः अजामः। लिटि अस्य धातोः रूपेषु विशेषः अस्ति। स विशेषः कः? तदर्थं सूत्रमस्ति। अज धातोः लिट् लकारे विवक्षिते धातोः स्थाने वि इत्ययम् आदेशः कर्तव्यः। केन सूत्रेण? तदर्थं सूत्रमस्ति अजेर् व्यघञपोः। सूत्रेऽस्मिन् कति पदानि सन्ति? अजेः इति षष्ठ्येकवचनान्तम् एकं पदं, वि दीर्घेकारान्तं लुप्तप्रथमैकवचनान्तं द्वितीयं पदं वि। अग्रे अघञपोः सप्तमी द्विवचनान्तम्। अजेः इति रूपम् अज धातोः एक स्थिपौ धातु निर्देशे अनेन वचनेन इति प्रत्यये अजि शब्दः भवति। तस्मात् अजि शब्दात् प्रातिपदिकात् षष्ठ्येकवचने ङसि रूपं भवति अजेः। अजेः अर्थात् अज धातोः स्थान षष्ठी वर्तते। अतः अज धातोः स्थाने अयम् अर्थः संजातः। अज धातोः स्थाने किं भवति? वि इत्ययम् आदेशो भवति। अज धातोः स्थाने वि इति आदेशो भवति। कदा भवति? कुत्र भवति इति विवक्षायां ज्ञातव्यम् इदं यत् सूत्रमिदं आर्धधातुके इत्यधिकारे वर्तते। अतः आर्धधातुके इति पदम् अनुवर्तते। आर्धधातुके इत्यत्र च या सप्तमी विभक्तिः वर्तते
सा विषय सप्तमी वर्तते, न तो पर सप्तमी। अतः आर्धधातुके इत्यस्य अर्थो भवति आर्धधातुक विषये। अजेः स्थाने वि आदेशो भवति आर्धधातुक विषये। आर्धधातुक संज्ञकाः ये प्रत्ययाः ते यत्र विवक्ष्यन्ते तस्मिन् विषये। आर्धधातुक प्रत्यय विवक्षायां प्रत्यय विधानात् प्रागेव, प्रत्यय विधानानन्तरं नहीं, अपितु प्रत्यय विधानात् प्रागेव प्रत्यय विवक्षायाम् एव अजेः स्थाने वि इति आदेशो भवति। किमर्थम् एतादृशः अर्थः कृतः इति इदानीमेव उच्यते। प्रथमम् अग्रिमस्य पदस्य अर्थो वक्तव्यः। तृतीयं पदम् अस्ति अघञपोः। घञ च अप च इति घञपौ। एतौ कृत्संज्ञकौ प्रत्ययौ स्तः। घञ प्रत्ययः अपि कृत्संज्ञकः, अप प्रत्ययः अपि कृत्संज्ञकः। न घञपौ इति अघञपौ, तयोः अघञपोः। एवं प्रकारेण अस्य पदस्य अर्थः कः सञ्जातः? घञपोः अविषये, अर्थात अजेः स्थाने यह वि इति आदेशो भवति आर्धधातुक प्रत्यय विवक्षायां, स आदेशः घञ प्रत्यय विवक्षायां न भवति, अप प्रत्यय विवक्षायां च न भवति। घञ अपौ प्रत्ययौ अपि आर्धधातुक संज्ञकौ स्तः। अतः एतयोः विवक्षायाम् अपि वि इति आदेशः प्राप्येत। तन्निवारणार्थम् उक्तम् अघञपोः इति। अतएव वृत्तौ लिखितम् अजेः वि इत्ययम् आदेशः स्यात्। अजेः धातोः स्थाने वि इति आदेशो भवति आर्धधातुक विषये। आर्धधातुके इत्यत्र सप्तमी विषय सप्तमी अस्ति, अतः आर्धधातुके पदस्य अर्थः जातः आर्धधातुक विषये। घञम् अपं च वर्जयित्वा, अर्थात घञ प्रत्यय विषये न भवति, अप प्रत्यय विषये च न भवति। इदानीम् इदं वक्तव्यं यत् आर्धधातुके इत्यत्र विषय सप्तमी किमर्थम् आश्रिता, पर सप्तमी किमर्थं नाश्रीयते। यदि आर्धधातुके इति पर सप्तमी आश्रीयेत तदा अर्थः कः स्यात्? आर्धधातुके प्रत्यये परतः अजेः स्थाने वि इति आदेशो भवति। तदा किं स्यात्? प्रथमम् आर्धधातुक संज्ञकः प्रत्ययः विधातव्यः, तदनन्तरं तस्मिन् प्रत्यये परे अजेः स्थाने वि इति आदेशः कर्तव्यः। तदा अज धातोः यङ् प्रत्ययः एव न स्यात्। यङ् प्रत्ययः अस्ति, धातोरेकाचो हलादे क्रियासमभिहारे यङ्, यङ् प्रत्ययो भवति क्रियासमभिहारे अर्थे। दृशार्थः क्रियासमभिहारः, पौनः पुण्यं च क्रियासमभिहारः। तस्मिन् अर्थे धातोः यङ् प्रत्ययो भवति। कस्मात् धातोः भवति? धातोः एकाचः हलादेः। यह धातुः हलादिः अस्ति, यश्च एकाच वर्तते,
तस्मात् धातोः भवति यंग प्रत्यय वृषार्थे पौनः पुण्ये च अर्थे। अज धातुस्तु एकाच यद्यपि अस्ति तथापि हलादिर नास्ति। अतः अज धातोः यंग प्रत्ययस्तु भवितुं नार्हति, नैव प्राप्नोति। कदा? यदा अर्धातुके प्रत्यये परतः इत्यर्थो विवक्ष्येत तदा प्रथमं यंग प्रत्ययः कर्तव्यः। स च यंग प्रत्ययः अर्धातुक संज्ञकः अज धातोः भवितुं नार्हति। तदा वेवीयते इति यङन्तं रूपं न सिद्ध्येत्। यदा उच्यते अर्धधातुक विषये अर्धधातुक प्रत्यय विवक्षायां प्रत्यय विधानात् प्रागेव भवति वि आदेशः, तदा यदा क्रिया समभिहारे अर्थे यंग प्रत्ययः विवक्ष्यते तदा विवक्षायां सत्याम एव किं भवति? अजेः स्थाने वि इति आदेशो भवति। वि इति आदेशानन्तरं वि इति धातुः हलादिः संजातः एकाच अपि अस्ति। अतः धातोरेकाचो हलादे क्रियासमभिहारे यंग इति यंग प्रत्ययो भवति। यंगि प्रत्यये संयंगो इति धातोर द्वित्वे वि वीय अभ्यास पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे ह्रस्वः इति ह्रस्वे गुणो यंग लुको इति सूत्रेण अभ्यासे इकारस्य गुणे एकारे वे वीय इति यङन्तस्य धातु संज्ञायां सनाद्यन्ता धातवः इति। तस्मात् ङित्वात् आत्मनेपदे वेवीयते इति रूपं सिद्ध्यति। अर्धातुके प्रत्यये परतः इत्यर्थ करने तु इदं रूपं न सिद्ध्येत्। तथैव कृदन्त प्रकरणे कृत्य संज्ञकाः प्रत्ययाः तब्यदादयः विधीयन्ते तेपि अर्धातुक संज्ञकाः सन्ति तिंशिभ्यः। अन्यः धातोः विहितः यः प्रत्ययः स सर्वोऽपि अर्धातुक संज्ञकः। तब्यदादिषु प्रत्ययेषु विधातव्येषु प्रत्यय विधानात् प्राक् यदि अजेः स्थाने वि इति आदेशो न स्यात् तदा प्रवेयम् इति रूपं न सिद्ध्येत्। यतोहि अचो यत् इति सूत्रेण यत् प्रत्ययो भवति कृत्य संज्ञकः स च अजन्तात् धातोर्भवति। अज धातुस्तु अजन्तः नास्ति, अतः तस्मात् यत् प्रत्ययो न स्यात्। इष्यते कदा भवति? यदा अर्धधातुके इत्यस्य अर्थः क्रियते अर्धधातुक विषये अर्धधातुक विवक्षायां तदा तब्यदादिषु प्रत्ययेषु विधातव्येषु प्रत्यय विधानात् प्रागेव अजेर् व्यघयकोः इत्यनेन अजेः स्थाने वि इति आदेशो भवति। आदेशानन्तरं वि इति धातुः अजन्तः अस्ति, अतः तस्मात् परः अचो यत् इति सूत्रेण यत् प्रत्ययो भवति। यति प्रत्यये धातोः ईकारस्य गुणे एकारे वेय प्र इति उपसर्गे प्रवेय तस्मात् प्रवेयम् इत्यपि रूपं सिद्ध्यति। तच्च अर्धधातुक विषये इत्यर्थ करणे एव सिद्ध्यति। अतः किमर्थं विषय सप्तमी आश्रिता इति संक्षेपेण व्याख्यातम्। अवगतम्? लिट् लकारः अस्ति, लिटः स्थाने ये तिवादयः आदेशाः भवन्ति। परस्मैपदे तिवादयः आत्मनेपदे तादयः, तेषाम् आर्धधातुक संज्ञा वर्तते लिट् च। लिडादेशस्तिङ् आर्धधातुक संज्ञकः स्यात्।
लिडादेशाः ये तिवादयः आर्धधातुसंज्ञकाः तेषु विवक्षितेषु अर्थात लिटि विवक्षिते लिट स्यात् तदानीं लिडादेशाः स्युः। तो लिटि विवक्षिते अजेः स्थाने अजेर्व्यखयपोः इति सूत्रेण वि आदेशो भविष्यति। पश्चात् लिट् लकारः अथवा लिट् लकारः पूर्वं क्रियतां तदनन्तरं वि आदेशः क्रियतां तदनन्तरं तिवादयः आदेशाः स्युः। परम अयम आदेशः घञ विषये न भवति अप विषये च न भवति। घञ प्रत्ययोपि भवति भावे इति सूत्रेण अकर्तरि कारके संज्ञायाम् इति सूत्रेण अज धातोश्च अप प्रत्ययोपि भवति। समुदो रजः पशुषु सूत्रं वर्तते। तेन सूत्रेण समी उपसर्गे उपपदे उदि उपसर्गे च उपपदे पशु संघात विषये पशुषु पशूनां यः संघातः तस्मिन् अर्थे किं भवति अज धातोः अप प्रत्ययो भवति। अपि पकारस्य इति संज्ञा पित अस्ति अकारः शिष्यते सम पूर्वक अज धातोः अपि प्रत्यये सम अज अ सम्मेलने समज सौ समजः समजः पशूनां पशूनां यः संघातः समुदायः सः उच्यते समजः। मानवानां न मानवानां समाजः तत्र घञ भवति। अप्रत्ययः पशूनां संघाते भवति मानवानां संघाते अप प्रत्ययो न भवति। कः प्रत्ययो भवति घञ प्रत्ययो भवति। घञ प्रत्यये गकारस्य इति संज्ञायां लशक्व तद्धिते यकारस्य इति संज्ञायां हलन्त्यम् उभयोर्लोपे तत्रापि अ इति शिष्यते। परन्तु घञ प्रत्ययः ञित् वर्तते। ञित्वात् तस्मिन् परे अज धातोः अकारस्य अत उपधायाः इति वृद्धिर्भवति आकारः। वृद्धोक्ततायाम् आज अ सम आज अ सम्मेलने समाज मनुष्याणां समाजः ब्राह्मणानां समाजः एवं प्रयोगो भवति। तत्र घञ प्रत्यये अपि घञ प्रत्यय विषये अपि अजेः स्थाने भी आदेशो न जातः। अप प्रत्यय विषये अपि अजेः स्थाने भी आदेशो न जातः। घञम् अपं च वर्जयित्वा अन्यत्र आर्धातुक प्रत्यय विवक्षायाम् अजेः स्थाने भी इति आदेशो भवति। अत्र वार्तिकम् अपि अस्ति। वलादा वार्ध धातुके वेश्यते। अजेर्व्यगयपो इति सूत्रेण यः अजेः स्थाने वि इति आदेशो विहितः सोऽयम् आदेशः वलादौ आर्ध धातुके वलाद्यार्थ धातुक विवक्षायां वा विकल्पेन इष्यते। विकल्पेन भवति भवति अपि नापि भवति। तेन रूपद्वयं तत्र सिद्ध्यति। कुत्र वलादौ आर्धातुके यत्र इडागमो भवति बलादेः आर्धातुकस्य इडागमो भवति तद् विषये एव बलाद्यार्धातुक विवक्षायां प्रत्यय विधानात् प्रागेव अनेन वार्तिकेन वि आदेशः विकल्प्यते। विकल्पेन भवति। भगवता भाष्यकृता तु अजेर्व्यघयपोः इति सूत्रे
अघयपोः इति पदम अपि प्रत्याख्यातम बलादा वार्धातुके वेश्यते इति वार्तिकम अपि प्रत्याख्यातम कथम तैर् व्याख्यातम अत्र अजेर वि इति सूत्रे वा लिटि इति सूत्रात् वा इति पदम अनुवर्त्यते। तर्हि सूत्रस्य अर्थो भवति अजेः स्थाने वि इति आदेशो वा भवति, विकल्पेन भवति। तदा तु सर्वत्रैव विकल्पः स्यात्, परं सर्वत्र तु विकल्पः नेष्यते। तदा भगवता भाष्यकृता व्याख्यातं यत् इयं व्यवस्थित विभाषा भवति। व्यवस्थित विभाषा आश्रयणीयात्र। व्यवस्थित विभाषा का भवति, कीदृशी भवति व्यवस्थित विभाषा? तत्र व्यवस्था भवति। कुत्र विकल्पः स्यात्, कुत्र नित्यं स्यात्, कुत्र इदं कार्यं नैव स्यात् इति व्यवस्था क्रियते। तो सा व्यवस्था अत्र कृता। सा व्यवस्था कृता वलादौ आर्धातुके विकल्पेन भविष्यति। अतः अस्य वार्तिकस्य आवश्यकता नास्ति। बलादावार्धातुके वेश्यते। वा इति पदस्य अनुवृत्त्या बलादौ आर्धातुके विकल्पेन वि आदेशो भविष्यति। बलादीन विहाय, बलादीन आर्धातुकान् विहाय अन्येषु आर्धातुकेषु अन्यार्धातुक विवक्षायां नित्यं भवति वि इति आदेशः। परन्तु घञ् अपि च न भवति। यादा व्यवस्था घञ् विषये अप विषये वि इति आदेशो न भवति, सर्वथैव न भवति। बलादौ आर्धातुके विकल्पेन भवति, अन्येषु आर्धातुकेषु नित्यं भवति। एवं च व्यवस्थित विभाषाश्रयणेनैव वार्तिक कार्यमपि सिद्धम्। अघञपोः इति पद प्रयोजनं, सूत्रे यत् पदम् अस्ति अघञपोः तत् प्रयोजनम् अपि सिद्धम्। अतः सूत्रे अघञपोः इति पदम् अपि न करणीयम्, अवार्तिकं च नाश्रयणीयम् इति भगवता भाष्यकृता व्याख्याता वर्तते। तस्यैव अभिप्रायम् आश्रित्य उक्तं बलादौ आर्धातुके वेश्यते इति। भवतु। तर्हि इदानीं लिटि लकारे प्रक्रिया दर्शनीया। अज धातोः लिटि लकारे विवक्षिते अथवा लिटि लकारे कृते तस्य स्थाने आर्धातुक संज्ञकेषु तिवादिषु प्रत्ययेषु विवक्षितेषु किं भवति? अजेर् व्यघञपोः इति सूत्रेण अज धातोः स्थाने वि इति आदेशो भवति। तदनन्तरं लिटः स्थाने तिवादयः आदेशाः भवन्ति, येषाम् आर्धातुक संज्ञा भवति। लिट् च लिडादेशस्तिङ् आर्धातुक संज्ञा स्यात्। भवतु। लिटः स्थाने तिप्, तिपः स्थाने णल्, णलि कृते रूपं जातं वि अ। धातोर्द्वित्वे वि वि अ। पूर्वस्य अभ्यास संज्ञायां ह्रस्वः इति ह्रस्वे। हलादिशेषस्तु कर्तव्य एव नास्ति, एकः एव हल वर्तते। आदिः इकारस्य ह्रस्वे वि वि अ। णलि परतः धातोः इकारस्य अचोयिनिति इति वृद्धौ गुणं बाधित्वा सार्वधातुकार्धातुकयोः इति सूत्रेण प्राप्तम् इकारस्य गुणं बाधित्वा अचोयिनिति इति वृद्धौ इकारस्य ऐकारे, ऐकारस्य आयादेशे विवाय इति प्रथम पुरुषैकवचने रूपं सिद्धम्। द्विवचने बहुवचने च तशः स्थाने अतुषि, झेः स्थाने उसी
वि इत्यादेशे अजस्य स्थान अजः स्थान अजः धातोः स्थाने वि अतुष वि उस धातोर्द्वित्वे अभ्यास कार्ये ह्रस्व इति ह्रस्वे वि अतुष वि उस अत्र सार्वधातुकारधातुकयोः इत्यनेन प्राप्तः यः गुणः सः असंयोगाल् लिट् कित् इत्यनेन अतुषादीनां कित्वात् किङिति च इति निषिध्यते, गुणो न भवति। तदा विवि अतुष विवि उष इत्यत्र इकारस्य इको यणचि इति यणि प्राप्ते तं बाधित्वा अचिष्णु धातु ब्रुवां योरियंगौ इति सूत्रेण इकारस्य स्थाने यङादेशे प्राप्ते तमपि बाधित्वा एरनेकाचो संयोग पूर्वस्य अनेन सूत्रेण सूत्रं घटते संयोगः पूर्वो न भवति य इवर्णः वर्तते इकारः तस्मात् पूर्वः संयोगः नास्ति। तदन्तो यो धातुः इकारान्तः विधातुः तदन्तस्य अनेकाचः अंगस्य वि इति अनेकाच अंगम वर्तते तस्य अजादौ प्रत्यये परतः अतुसि उसी च परतः यणादेशो भवति। इकारस्य यणि यकारे विव य अतुष विव य उस वर्ण सम्मेलने विव्यतुष विव्युस् ऋत्वे विसर्गे विव्यतुः विव्युः इति रूपे सिद्धे। विव्यतुः विव्युः इत्यत्र प्रश्नः अस्ति कः पंक्तिरस्ति ग्रन्थे अत्र वकारस्य हल परत्वात् उपधायां च इति दीर्घे प्राप्ते अचः परस्मिन्निति स्थानिवद् भावेन अच् परत्वम् अस्ति पंक्तिः पठ्यते। विव्यतुः विव्युः इत्यत्र विवाय इत्यत्र न विव्यतुः विव्युः इत्यत्र इकारस्य एरनेकाचो संयोग पूर्वस्य इति सूत्रेण यणि यकारे कृते अयं प्रश्नः जायते यत् हल वर्तते यकारः तत्परकः धातोः उपधाभूतः वर्तते वकारः विव्य विव्य इति रूपम् अस्ति तत्र हल यकारः तत्परकः उपधाभूतः वकारः अतः तस्मिन् परे इकः वि इत्यत्र इकारस्य दीर्घः स्यात् उपधायां च इति सूत्रेण अल्परयोः उपधाभूतयोः रेपवकारयोः परतः इको दीर्घो भवति यथा उर्द कुर्द खुर्द गुर्द इत्यादिषु धातुषु दीर्घः कृतः तथैव अत्रापि प्राप्नोति। उर्द खुर्द इत्यादिषु उपधाभूतः रेफः आसीत् अत्र उपधाभूतः वकारः अस्ति स च हल परकः अस्ति हल अस्ति यकारः तत्परकः उपधाभूतः वकारः तस्मिन् परे सति यः इक् इकारः तस्य स्थाने उपधायां च इति सूत्रेण दीर्घेण भवितव्यं कथं न क्रियते दीर्घः विव्यतुः विव्युः इति रूपं कथं न साध्यते रूपं तु साधयित्वा दर्शितं विव्यतुः विव्युः इति। अतः अयं प्रश्नः अत्र विव्यतुः विव्युः इति रूपयोः वकारस्य हल परत्वात् उपधाभूतः यः वकारः सः यकार रूप हल परकः अतः उपधायां च इति दीर्घे प्राप्ते दीर्घः प्राप्तः अस्ति स दीर्घः कस्मान्न भवति इति प्रश्नः अस्ति। तस्य प्रश्नस्य उत्तरं ग्रन्थकृता स्वयमेव दीयते अचः परस्मिन् नीति स्थानिवद् भावेन अच् परत्वम् अत्र हल परत्वं नास्ति उपधाभूतस्य वकारस्य हल परत्वं नास्ति कथं नास्ति वकारात् परः हल तु दृश्यते यकारः
तर्हि कथम उच्यते हल परत्वं नास्ति? तत्र समाहितम् ईकारस्य स्थाने यः यणादेशः जातः यकारः तस्य स्थानिवद् भावो भवति अचः परस्मिन् पूर्वविधौ इति सूत्रेण। परनिमित्तकः अजादेशः स्थानिवत् स्यात्। अजादेशः कः? ईकारस्य स्थाने यणादेशः, सः परनिमित्तकः। अजादौ अतुषी उसी प्रत्यय परतः संजातः, तस्य स्थानिवद् भवति। अजादेशस्य स्थानिवद् भावो भवति। कदा भवति? तो पूर्व विधौ, पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये। पूर्वत्वेन दृष्टः कः? स्थानीभूतात् अचः ईकारात् पूर्वत्वेन दृष्टः वर्तते इकारः, तस्य इकारस्य दीर्घादेशः कर्तव्यः अस्ति तस्मिन् कर्तव्ये। अचः परस्मिन् पूर्वविधौ इति सूत्रेण अजादेशः यः यणादेशः ईकारस्य स्थाने यकारः तस्य भवति स्थानिवद् भावः। अनेन सूत्रेण स्थानिवद् भावेन किं भवति? स्थानिनि सति यद् भवति तद् भवतु, स्थानिनि सति यन्न भवति तन्न भवतु। उभयोः अतिदेशः भवति, भावातिदेशोऽपि अभावातिदेशोऽपि। सच्चा सच्चापि कामम् अतिदिश्यतां नेह भारोस्ति भाष्यकृत वचन। अत्र स्थानिनि ईकारे सति यद् भवितुं नार्हति। किं भवितुं नार्हति? दीर्घः भवितुं नार्हति। तस्मात् स्थानिनि ईकारे सति वकारस्य उपधाभूतस्य हल्परत्वं नास्ति। अतः स्थानिनि ईकारे सति यद् भवितुं नार्हति, यह दीर्घः भवितुं नार्हति, सदीर्घादेशः आदेशे यकारे विद्यमानेपि भवितुं नार्हति। अवगतम्? ईकारस्य आदेशः यः यकारः तस्य स्थानिवद् भावेन तस्मिन् यकारे स्थानिगतम् अच्त्वम् आयातम्। स्थानीयः इकारः तद्गतः यः धर्मः अच्त्वं, तत् अच्त्वं यकारे आगतम्। तो यकारः इदानीम् अच् संजातः। अतः वकारः यः उपधाभूतः स हल् परको नास्ति, अतो न भवति दीर्घः। अचः परस्मिन् इति स्थानिवद् भावेन अच् परत्वम्। कथं जातम् अच् परत्वम्? स्थानिवद् भावेन यकारे अच्त्वम् आगतम्। न च न पदान्त इति निषेधः। पुनः उच्यते अत्र तु स्थानिवद् भावः एव भवितुं नार्हति। कुतो भवितुं नार्हति? यतोहि न पदान्त दुर्वचन वरे यलोप स्वर सवर्णानुस्वार दीर्घ जश्चर विधिषु। अनेन सूत्रेण पदस्य अचर्मा वैवे कार्ये कर्तव्ये दुर्वचनादौ च विधौ कर्तव्ये अजादेशस्य स्थानिवद् भावो न भवति। स्थानिवद् भावो निषिध्यते न पदान्त इति सूत्रेण। अत्र दीर्घादेशः कर्तव्यः अस्ति, दीर्घविधिः कर्तव्यः अस्ति। अतः दीर्घविधौ कर्तव्ये स्थानिवद् भावस्य निषेधो भविष्यति। स्थानिवद् भावस्य निषेधे सति यकारे आदेशे अच्त्वं नागमिष्यति। अतः यकारः हल एव भवति। तस्मिन् हलि परे यः उपधाभूतः वकारः ततः पूर्वस्य इकारस्य दीर्घस्तु प्राप्त एव। कथम उच्यते अच् परत्वम्? अच् परत्वं तदा स्यात् यदा स्थानिवद् भावो भवेत्। स्थानिवद् भावस्तु भवितुं नार्हति। न पदान्त इति सूत्रेण निषेधो भवति। अतः स्थानिवद् भावाभावात् अच् परत्वं नास्ति। तस्य समाधानम् उच्यते स्वर दीर्घ य लोपेषु लोपाजादेश एव न स्थानिवत् इत्युक्ते। वार्तिकृता उक्तम् अस्ति स्वर कार्ये कर्तव्ये, दीर्घ कार्ये कर्तव्ये, यलोप कार्ये च कर्तव्ये। केवलं लोप रूपः यः अजादेशः तस्य स्थानिवद् भावो निषिध्यते। अत्र दीर्घ कार्यं कर्तव्यम् अस्ति,
अजादेशः अत्र लोपरूपः नास्ति, यणादेशः अस्ति, अतः अत्र स्थानिवद्भाव निषेधो भवितुं नार्हति। तस्मात् अच् परत्वात् दीर्घो न भवति इति सिद्धम्। भवतु अत्रैव पाठविरामो विधेयः। ओम शांति शांति शांति।